Yes. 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 No, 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 no. इदानीं पुनः क्रीडामि रे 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 मूर्ख सम्पूर्णदिनं क्रीडन् एव भवति ज्ञानमेव नास्ति विद्यालये किमपि पठितवान् वा न वा दादा अस्माकं विद्यालये न कोऽपि शिक्षकः सम्यक् पाठयति सर्वेऽपि शिक्षकाः अज्ञानिनः एव सन्ति भवान् तु श्वेतकेतुवदेव वदति कः सः श्वेतकेतु भवान् क्रीडां त्यजतु अहं कथां वदामि आरुणीपुत्रः श्वेतकेतु नाम बालकः द्वादश वर्षाणि गुरुकुले अधीत्य गृहं गच्छन्नस्ति अहं सर्वं जानामि राजतन्त्रं प्रजातन्त्रं राष्ट्रनीतिः अर्थशास्त्रं किं न जानामि सर्ववेदपण्डितः अस्मि अहम् इति मत्वा गृहं गच्छन्नस्ति पिता मम पाण्डित्यस्य दर्शनेन बहु आनन्दितो भविष्यति हा पुत्रा श्वेतकेतो भगवन् अभिवादये अहं गुरुकुले सर्वान् वेदान् अधीत्य इह आगतोऽस्मि नासीन्मत्सदृशश्छात्रो नाभून्मत्सदृशो बली न स्यान्मत्सदृशो धीमान् ना ज्ञातं मम किञ्चन सौम्या श्वेतकेतु किं महामना अनूचानमानी स्तब्धोऽसि भगवन् सत्यं ब्रवीमि ब्रह्माण्डस्य कोणे कोणे विद्यमानं सर्वमपि अहं जानामि हे सौम्या इदमेकं वद येन अश्रुतं श्रुतं भवति अमतं मतं भवति अज्ञातं विज्ञातं भवति यस्य विज्ञानेन सर्वमिदं विज्ञायते उत तमादेशम् अप्राक्ष्यः एकविज्ञानेन सर्वविज्ञानं भगवन् कथमेवं सम्भवति यथा मृत्पिण्डस्य सम्यक् ज्ञानेन सर्वोऽपि मृद्विकारः ज्ञायते मृद्विकारजातं घटादिकं वागालम्बनमात्रं नामैव केवलं मृत्तिका एव तु सत्यं वस्तु अस्ति एवं कारणस्य विज्ञानेन कार्यमिदं सर्वं ज्ञायते यस्य ज्ञानेन किमपि ज्ञातव्यं नावशिष्यते तत् तत्त्वं ज्ञातं वा इतः पूर्वं नाहमिदमश्रौषं मम गुरवः कथं गुणवते छात्राय मह्यम् इदं न अवक्ष्यन् ते एव न जानीयुः श्वेतकेतुः अहङ्कारेण एवम् अवोचत् अनन्तरं किं जातम् यस्य ज्ञानेन सर्वं ज्ञायते तत् तत्त्वं किम् यदि तत्त्वं प्रत्यक्षीकर्तुम् इच्छसि तर्हि न्यग्रोधफलम् आनय इदं भगवन् उपहृतं फलं तत् फलं भिन्दि भिन्नं भगवन् किमत्र पश्यसि अणुतराः इमाः धानाः बीजानि च पश्यामि भगवन् आसां धानानाम् एकां धानां भिन्दि भिन्ना भगवन् किमत्र पश्यसि भगवन् न किञ्चन सौम्या श्रद्धत्स्व यत् सूक्ष्मम् अदृश्यं द्रष्टुं न पारयसि तस्मिन्नेव महान्यग्रोधः तिष्ठति अस्य वृक्षस्य यत् कारणीभूतं सूक्ष्मतमम् अनुभूतं वर्तते तत् सत्यं स आत्मा ऐतदात्म्यमिदं सर्वं तस्य विज्ञानेन किमपि ज्ञातव्यं नावशिष्यते तत् त्वमसि श्वेतकेतो